करस्थकदली चोत सनसेक्षु कपित्थकं मलसूर्यप्रभं देवं वन्दे बालगणाधिपम् पाशाङ्कुशापूपकपित्थजम्बूफलं तिलां चेक्षुमपि सनहस्तै धत्ते सदायस्तरुणारुणाभः पायात् तरुणो गणेशः नारिकेळूतकदली गुडपायसधारिणम् शरच्चशाङ्कसदृशं भजे भक्तगणाधिपम् भेतालशक्तिशरकानुकखेटखड्ग खट्वाङ्गमुद्गरगदाङ्कुशपाशहस्तान् शूलं च कुन्त परशुध्वीरं गणेशमरुणं सततं स्मरामि आलिङ्ग्य देवीं सन्ध्यारुणं पाशश्रुणीं वहस्तं भयावहं शक्तिगणेशमीडे यः पुस्तकाक्षगुणदण्डकमण्डलश्रीः निर्वर्त्यमानकरभूषणमिन्दुवर्णं स्तम्भेरमाननचतुर्भुज शोभमानम् त्वा संस्मरेति ध्वजगणाधिपतिं स धन्यः पक्वचूतफलकल्पमञ्जरी मिक्षुरसातल मोदकैः सह उद्वहन् परशुहस्रे नमः श्रीसहाययुत देवपिङ्गण टिराब्जन्दािमं वीणाशालिगुञ्जाक्षसूत्रकं रगदुच्छिष्टनामायम् गणेशः पातु मेचकः आशाङ्कुशं धरन्नाम फलाशी चाक्षुवाहनः विघ्नं निहतु नः सर्वं रत्नवर्णो विनायकः दन्तं प्रकल्पलतापाश रत्नकुम्भोमशोभितम् बन्धूककमनीयाङ्गं ध्याये क्षिप्रविनायकम् अभयवरदहस्त पाषदन्ताक्षमालः परमशुधत्रिशेषं मुग्गरं मोदकं च विदधातु नरसिंहः पञ्चमातङ्गवक्त्रः कनकरुचिरवर्णः हे रम्बनामा बिभ्राणशुकबीजपूरकमलं माणिक्यकुम्भाङ्कुशान् पाशं कल्पलतां च बाणकलिका रोतः सरो निःसरः श्यामो रक्तसरोरुहेण सहितो देवी च यस्यान्तिके गौराङ्गोवरदानहस्तकमलो लक्ष्मीगणेशो बीजपूरक जक गदा। जकबीजपूरकगदा दन्तेक्षुबाणैः समं बिभ्राणो मणिकुम्भशालिकिनिशं पाशं च वक्त्राञ्चितं गौराङ्ग्यारुचिरारविन्दयुतया देव्या सनाधान्तिक शोणाङ्ग शुभमात्मनोतु भवताम् नित्यम् गणेशो महान् शुङ्खेषु च पुभेषु घ्नेश्वरो विजेश्वय गौरहनीय गौरः पाशाङ्कुशापूपकुठारदन्त चञ्चत्करं चारुतराङ्गुलीयं पीतप्रभं कल्प स्तमा भजामि नृत्यैकपदं गणेशं प्रह्लादिशालिकि निषेक्षुक चापबाण दन्तप्ररोह कबर का कनकोज्वलाङ्ग आलिङ्गनोद्यतकर तटि चाहकट्वा देवाद्यदि शत्रुभयमूर्ध्व गणेश्वरन्ते रक्षो रक्ताङ्गरागांशुक कुसुमयुतस्तुन्दिलचन्द्रमौळि नेत्रैर्युक्तस्त्रिभिर्वामनकरचरणो बीजपुरं दधानः हस्ताग्रापाशाङ्कु शरदवदरो नागवत्रो हिभूषो देवः पद्मासनस्थो भवतु सुखकरो भूतये विघ्नराजः तिन्धूराभमिभाननम् त्रिनयनम् हस्ते च पाशाङ्कुशौ बिभ्राणम् मधुमत्कपालमनिशम् साध्विन्दुमौळिम् भजे पुष्ट्याश्लिष्टतमम् त्वजाग्रकरया पद्मोल्लसद्धस्तया द्यो न्याहितपाणिमातवसु मत्पात्रो गजेंद्रवदनं गजेन्द्रवदनं साक्षाच्चलत्कर्णसु चामरम् हेमवर्णं चतुर्वाहं पाशाङ्कुशधरं वरं स्वदन्तं दक्षिणे हस्ते सव्ये त्वाम्रफलं तथा पुष्करे मोदकं चैव

विघ्नपयोधरः पवनः करदृतकमः सदास्तु मे भूत्वै हरिद्राभं चतुर्बाहुं हरिद्रावदनं प्रभुं पाशाङ्कुशौधरं देवं मोदकं दन्तमेव च भक्ताभयप्रदातारं वन्दे विघ्नविनाशनम् लम्बोदरं श्यामतमनुं गणेशं कुठारमक्षेस्रजमूर्ध्वगात्रं सलड्डुकं दन्तमधाकराभ्यां च दधानमीडे अशाङ्कुशस्वदन्ताम्रफल नाखुवाहनः विघ्नं निहन्तु नः शोणः सृष्टिदक्षो विनायकः गदादन्तेक्षुचापं सुमं बिभ्राणो मणिकुम्भशाली कलशं पाशं सृणिं चार्जकं गौरं व्यारुचिरारविन्दकरय देव्या समालिङ्गतः शोणाङ्गशुभमातनोतु भजता मुद्दण्डविघ्नेश्वरः आशाङ्कुशौ दन्त दधान स्पाटिकप्रभः रक्तां गणपतिर्मुदे स्वादृणं मोचका क्षमालां कुठारं च रत्नपात्रं स्वदन्तकम् धत्ते कर तेर पिकना राजो ढूंढी नामा मुदेश्वरना स्वदंता पाशां कुशरत्ना पारतम कार्यिर्थ धानों हरि नील गात्रह रक्तांशुको रत्न कीरीटमाली भूतवाही सदा में ध्रुव मुखोगणी शहर श्रीमत्ती दक्षे दधानैकरै करैः पाशाञ्चामृतपूर्णकुम्भमभयं वामे दधानो मुदा पीठे स्वर्णमयरविन्दविलस सत्कर्णिकाभासुरेः स्वासीनस्त्रिमुखः पलाशरुचिरो नागाननः पातु नः वीणां कल्पलता च वरदं दक्षे विधत्ते करै रामे तामरसं च रत्नकलशं सन्मञ्जरीं चाभयं शुण्डादण्डलसन्मेघी मृगवदन शम्भेन्दु गौरशुः दिव्यद्रत्ननिभाशुको पायादपायत्सनः योगारूढो योगपट्टाभिरामो बाणार्काभश्चेन्द्रनीयांशु काढ्यः पाशे चक्षान् योगदण्डं दधानो पायान्नित्यं योगविघ्नेश्वरो नः तप्त काञ्चन महत्तनु दीप्तां कुशं शरं चाक्षं दन्तं दक्षे वहन्करै वामे पाशं कार्मुखं च लतां जम्बूदधत्करै रक्तां शुक भूय दुर्गा गणपतिर्मुदे बालार्कुण कान्ति वामे बालां वहन्नम् हस्ताम् गौराङ्गीं रत्नशोभाख्यां दक्षिं कुंश वरदानं वामे पाशं च पायसपात्रं नीलांशुकलसमानः पीठे पद्मारुणे तिष्ठन् सङ्कटहरणः पायात् सङ्कटपूगाद्गजाननो नित्यम् バい